श्री शनि रक्षास्तवः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः शिरः सनश्चरश्येमं चकारस्तवमुत्तमम्। ॐ अस्य श्री शनि स्तवराजस्य सिन्धुदीपऋषिः गायत्री छन्दः श्री शनश्चर देवता श्री शनश्चर प्रीत्यर्थे पाठे विनियोगः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः।
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातोऽखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनिश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः
पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकी कण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु
स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु सिकीकण्ठनिवः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्दो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं सौरिर्नाम्बलर्युतं सुखे पुत्री चिरायुश्च भवेन्नात्र संशयः। इति श्री शनि रक्षास्तवः श्री शनिश्चरार्पणमस्तु। ओम शं शनिश्चराय नमः।